ओं प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयाः कामार्थसिद्धिः। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमवे च विघ्नराजेन्द्र धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतनामानि त्रिसन्ध्याय पठे नरनाश विघ्नभयं सर्वसिद्धिकरं प्रभो। विद्यार्थी लभिते विद्यां धनार्थी लभिते धनं पुत्रार्थी लभिते पुत्रान् मोक्षार्थी लभिते गतिर्म जपत गणपति स्तोत्रम षड्मिषारण्य फलं लभेत संवत्सरेण सिद्धिंच लभिते नात्र संशयः। अष्टाभ्यो ब्राह्मणभ्यश्च लिखित्वाया समर्पयात् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः।